ओम श्री गणेशाय नमः। अथ श्री हनुमदष्टोत्तर शतनाम स्तोत्रम्। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि। पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः। शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः। सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदतिक्रमणः सीता शोकहेतुहरो हरिः। बलिराक्षसंहरता दशकण्ठमदापहः बुद्धिमान्यर्ऋतवधू कण्ठसूत्रविदारकः। सुग्रीवसचिवो भीमो भीमसेन सहोदरः। सावित्रविद्यासंसेवी चरितार्थो महोदयः। वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंशुकाभोग्रयतनु ऋजुरोमा महामतिः। महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिकागर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम्। अक्षशत्रुविनिघ्नश्च रक्षोमात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः। सर्वप्रियः सर्वकाम प्रदः प्रांशो मुखः शुचिः। विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः। भरतप्रेमजनकश्चि रवासामहोक्षधृक्। महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः। महौषधोपहर्ता च वृषपर्वा वृषोदरः। सूर्योपलालितः स्वामी पारिजातावतंसकः। सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः। रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः। सुदर्शनकरो व्यक्तो व्यक्त्याश्चोदुन्दुविश्वनः। सुवेलचारी मेनाक हर्षदो हर्षणप्रियः। सुलभः सुव्रतो योगी योगिसेव्यो भयापहः। वालाग्निमथितानेक लङ्कावासिगृहोच्चयः। वर्धनो वर्धमानश्च रोचिष्णु रोमशो महान्। महादष्ट्रो महाशूरः सद्गतिः सत्परायणः। सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान्। मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः। जितारातिः षडुर्मिश्च सर्वप्रियहिते रतः। एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ। हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः। प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः। एतैर्नामभिरव्यग्रे रुच्यते हनुमान् भवान्। ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे। भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यं आरोग्यं दीर्घमायुषं। प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च। वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि। पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः। शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः। सौमित्रिजीवनकरो
लङ्काविक्षोभकारकः उदतिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षसंहर्ता दशकण्ठमदापहः बुद्धिमान्यर्ऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेन सहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंशुकाभोग्रयतनु ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिकागर्भनिर्भीत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षोमात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशो मुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चि रवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्त्याश्चोदुन्दुविश्वनः सुवेलचारी मेनाक हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथितानेक लङ्कावासि गृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमशो महान् महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडुर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रे रुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यम् आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदतिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षसंहर्ता दशकण्ठमदापहः बुद्धिमान्यर्ऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेन सहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंशुकाभोग्रयतनु ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान्
सिंहिका गर्भ निर्भेत्ता भेत्ता लंका निवासिनाम् अक्षशत्रु विनिघ्नश्च रक्षोमात्य भयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशो मुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चि रवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्त्याश्चोदुन्दुविश्वनः सुवेलचारी मेनाक हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथितानेक लङ्कावासि गृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमशो महान् महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडुर्मिश्च सर्वप्रियहिते रतः एतैर्नाम पदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रे रुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यम् आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढभृतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदतिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षसंहर्ता दशकण्ठमदापहः बुद्धिमान्यर्ऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेन सहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंशुकाभोग्रयतनु ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भ निर्भेत्ता भेत्ता लंका निवासिनाम् अक्षशत्रु विनिघ्नश्च रक्षोमात्य भयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशो मुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चि रवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः
सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्त्याश्चोदुन्दुविश्वनः सुवेलचारी मेनाक हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथितानेक लङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमशो महान् महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडुर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रे रुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यं आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रं पाणिं चेतसि धीमहि पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदतिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षसंहर्ता दशकण्ठमदापहः बुद्धिमान्यर्ऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेन सहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंशुकाभोग्रयतनु ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षोमात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशो मुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चि रवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्त्याश्चोदुन्दुविश्वनः सुवेलचारी मेनाक हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथितानेक लङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमशो महान्
महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडुर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रे रुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यम् आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्ष्यः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदतिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षसंहर्ता दशकण्ठमदापहः बुद्धिमान्यर्ऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेन सहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंशुकाभोग्रयतनु ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भीत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रु विनिघ्नश्च रक्षोमात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशो मुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चि रवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्त्याश्चोदुन्दुविश्वनः सुवेलचारी मेनाक हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथितानेक लङ्कावासि गृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमशो महान् महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडुर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रे रुच्यते हनुमान् भवान्
ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे। भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यम् आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि। पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदतिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षसंहरता दशकण्ठमदापहः बुद्धिमान्यर्ऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेन सहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंशुकाभोग्रयतनु ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिकागर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षोमात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशो मुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चि रवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्त्याश्चोदुन्दुविश्वनः सुवेलचारी मेनाक हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथितानेक लङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमशो महान् महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडुर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रे रुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे। भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यम् आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि
पारिजातप्रियो योगी हनुमान्हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदतिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षसंहर्ता दशकण्ठमदापहः बुद्धिमान्यर्ऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेन सहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंशुकाभोग्रयतनु ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिकागर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षोमात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशो मुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चि रवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्त्याश्चोदुन्दुविश्वनः सुवेलचारी मेनाक हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथितानेक लङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमशो महान् महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडुर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रे रुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यम् आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि पारिजातप्रियो योगी हनुमान्हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदतिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षसंहर्ता दशकण्ठमदापहः बुद्धिमान्यर्ऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो
भीमसेन सहोदरः सावित्रविद्या संसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंशुकाभोग्रयतनु ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भ निर्भीत्ता भेत्तालंका निवासिनाम् अक्षशत्रु विनिघ्नश्च रक्षोमात्य भयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशो मुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेम जनकश्चि रवासा महोक्षधृक् महास्त्रबन्धन सहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्त्याश्चोदुन्दुविश्वनः सुवेलचारी मेनाक हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथितानेक लङ्कावासि गृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमशो महान् महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडुर्मिश्च सर्वप्रियहिते रतः एतैर्नाम पदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रे रुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यं आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षसंहर्ता दशकण्ठमदापहः बुद्धिमान्यर्ऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेन सहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंशुकाभोग्रयतनु ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भ निर्भीत्ता भेत्तालंका निवासिनाम् अक्षशत्रु विनिघ्नश्च रक्षोमात्य भयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम
प्रदः प्रांशो मुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चि रवासामहोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्त्याश्चोदुन्दुविश्वनः सुवेलचारी मेनाक हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथितानेक लङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमशो महान् महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडुर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रे रुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यं आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रं पाणिं चेतसि धीमहि पारिजातप्रियो योगी हनुमान्हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षसंहर्ता दशकण्ठमदापहः बुद्धिमान्यर्ऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेन सहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंशुकाभोग्रयतनु ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिकागर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षोमात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशो मुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चि रवासामहोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो
व्यक्त्याश्चोदुन्दुविश्वनः सुवेलचारी मेनाक हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथितानेक लङ्कावासि गृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमशो महान् महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडुर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रे रुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यम् आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षसंहर्ता दशकण्ठमदापहः बुद्धिमान्यर्ऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेन सहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंशुकाभोग्रयतनु ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भीत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षोमात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशो मुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चि रवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्त्याश्चोदुन्दुविश्वनः सुवेलचारी मेनाक हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथितानेक लङ्कावासि गृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमशो महान् महादष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडुर्मिश्च
सर्वप्रियहिते रतः एतैर्नाम पदैर्दिव्यैर् यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद् भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रे रुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यम् आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते।